द्वादश ज्योतिर्लिङ्गस्तोत्रम्। सौराष्ट्रदेशे विशदेति रम्ये ज्योतिर्मयं चन्द्रकलावतंसं भक्तिप्रदानाय कृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये। श्रीशैलसङ्गे विभूतातिसङ्गे तुलाद्रितुङ्गेऽपि मुदा वसन्तं तमर्जुनं मल्लिकपूर्वमेकं नमामि संसारसमुद्रसेतुम्। अवन्तिकायं विहितावतारं मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थं वन्दे महाकालमहासुरेशं। कावेरिका नर्मदयोः पवित्रे समागमे सज्जनतारणाय सदैव मां दातृ पुरे वसन्तं ओङ्कारमीशं शिवमेकमीडे। पूर्वोत्तरे प्रज्वलिका निधाने सदा वसन्तं गिरिजासमेतं सुरासुराराधितपादपद्मं श्रीवैद्यनाथं तमहं नमामि। याम्ये सदङ्गे नगरेति रम्ये विभूषिताङ्गं विविधैश्च भोगैः सद्भक्तिमुक्तिप्रदमेशमेकं श्रीनागनाथं शरणं प्रपद्ये। महाद्रिपार्श्वे च तटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः सुरासुरैर्यक्षमहोरगाज्ञै केदारमीशं शिवमेकमीडे। सह्यादिशीर्षे विमले वसन्तं गोदावरीतीरपवित्रप्रदेशे यद्दर्शनात् पातकमासुनाशं प्रयाति तं त्र्यम्बकमेशमीडे। सुताम्रपर्णी जलराशियोगे निबध्य सेतुं विशिखैरसङ्ख्यैः श्रीरामचन्द्रेण समर्पितं तं रामेश्वराख्यं नियतं नमामि। यं ढाकिनी शाकिनीका समाजैः निषेव्यमानं पिशितासनैच्छा सदैव भीमादिपदप्रसिद्धं तं शङ्करं भक्तहितं नमामि। आनन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापवृन्दं वाరణासीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। इलापुरे रम्यविशालकेऽस्मिन् समुल्लसं तं च जगद्वरेण्यं वन्दे महोदारतरस्वभावं घृष्णेश्वराख्यं शरणं प्रपद्ये। ज्योतिर्मय द्वादशलिङ्गकानां शिवात्मनां प्रोक्तमिदं क्रमेण स्तोत्रं पठित्वा मनुज्योतिभक्त्वा फलं तदालोक्य निजं भजेच्छा।